ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। तस्मिन् 12 पाठे सर्वादौ वयं सूत्रं पठितवन्तः, महाराजप्रोष्ठपदाढ्ठञ् इति। तेन नाम सास्यदेवता इत्यस्मिन् अर्थे महाराज इत्यस्मात् शब्दात् प्रोष्ठपद इत्यस्मात् च शब्दात् ठञ् इति प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। तदनन्तरं सूत्रं पठितं देवताद्वन्द्वे च। गतसूत्रस्य उदाहरणानि माहाराजिकम् इति अपि च प्रौष्ठपदिकम् इति उदाहरणद्वयं साधितं। ततः देवताद्वन्द्वे च इति सूत्रं पठितं। तत्र यद्यपि तद्धितप्रकरणस्थं न तत्सूत्रं, परन्तु तदेव उभयपदवृद्धिविधानार्थं तत्सूत्रम्, उभयपदादिवृद्धिविधानार्थं तत्सूत्रम्, एवं खलु। अतः तत्र नाम देवताद्वन्द्वे तत्र पूर्वपदम् उत्तरपदं च यद्भवति तस्य तयोः आद्योः अचोः वृद्धिः भवति। ङिति किति च परतः आग्निमारुतम् इति रूपम् अस्माभिः साधितं। तत्रैव कश्चन निषेधः अपि पठितः। उत्तरपदस्य तु इन्द्रशब्दस्य तु द्वन्द्वे वृद्धिः न भवति आद्यस्य अचः, अतः नेन्द्रस्य परस्य इति सूत्रं पठितं। तत्र परस्य इन्द्रस्य वृद्धिर्न स्यात् इति तस्य अर्थः अपि पठितः। ततः रूपं तत्र साधितम् अस्माभिः सौमेन्द्रः। पूर्वपदत्वेन यदि इन्द्रशब्दः भवति तदा तु वृद्धिः भवत्येव, यथा ऐन्द्राग्निः, तदा उभयपदवृद्धिः भवत्येव। तदनन्तरम् अस्माभिः सूत्रं पठितं दीर्घाच्च वरुणस्य इति। दीर्घात् परस्य वरुणस्य न वृद्धिः, नाम उभयपदवृद्धौ उत्तरपदस्य आद्यस्य अचः वृद्धिः या प्राप्ता सा वृद्धिः एतेन निषिध्यते। सम्यक् ऐन्द्रावरुणम् इति रूपं सिद्ध्यति। ततः दीर्घात् किम् इति पृष्टे सति आग्निवारुणम् इति इत्यत्र आग्नि इत्यत्र इकारात् परतः नास्ति, नाम इकारः अत्र ह्रस्वः वर्तते, दीर्घात् परतः वरुणशब्दः नास्ति, अतः तस्य वृद्धेः निषेधोऽपि न भवति। आग्निवारुणम् इति रूपं भवति। ततः आग्निवारुणीम् अनड्वाहिमा लभेत इति तत्र क्वचित् उदाहृतं, नाम वाक्येषु उदाहृतम् उदाहरणमपि आग्निवारुणीम् इति तत्र प्रदत्तं प्रसङ्गानुरोधेन। एतावत् पठित्वा ततः परम् अस्माभिः वार्तिकं पठितं। तत्र तदस्मिन् वर्तत इति नवयज्ञादिभ्य उपसङ्ख्यानम् इति। तत्र तदस्मिन् वर्तते इत्यस्मिन् अर्थे नवयज्ञादयः ये सन्ति केचन शब्दाः, तेभ्यः तत्र ठञः उपसङ्ख्यानं वक्तव्यं। नाम महाराजप्रोष्ठपदाठञ् इत्यत्र पठितमिदं वार्तिकं भवति। तत्र नवयज्ञः तत्र वर्तते अस्मिन् काले इति, नावयज्ञिकः कालः इति तत्र उदाहरणम् अस्माभिः साधितं। नावयज्ञिकः ठञ् सति। एवमेव पाकयज्ञः वर्तते यस्मिन् काले सः कालः पाकयज्ञिकः कालः इति तत्र इदमपि उदाहरणं पठितं। तदनन्तरं वार्तिकम् अस्माभिः पठितं पूर्णमासादन्वक्तव्यः इति। पूर्णः मासः यस्यां वर्तते इति पौर्णमासी तिथिः इति। तत्र पूर्णमासशब्दात् अणप्रत्ययः
स्त्रीत्वविवक्षायां ङीपि सति पौर्णमासी इति रूपं साधितम् इति तत्र इमानि अस्माभिः तत्र सूत्राणि वार्तिकानि च गतपाठे पठितानि। तत्र 12 पाठे, गतपाठः 12 पाठः आसीत्। इदानीं रक्ताद्यर्थकप्रकरणस्यास्य तत्र 13 पाठः अस्माकं क्रमे आरब्धः भवति। अस्मिन् 13 पाठे वयम् अग्रिमं सूत्रं सरामः, अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं तत्र भवति एवं: पितृव्यमातुलमातामहपितामहाः इति। तत्र सूत्रे एकमेव पदं भवति, पितृव्यमातुलमातामहपितामहाः। प्रथमाविभक्तेः बहुवचनान्तमिदं पदं भवति। इतरेतरयोगद्वन्द्वः अत्र भवति। तत्र पितृव्यश्च मातुलश्च मातामहश्च पितामहश्च पितृव्यमातुलमातामहपितामहाः। एवं रीत्या द्वन्द्वतया विग्रहः क्रियते। तद्धिताः इत्यनुवर्तते ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि अत्र लभ्यते। तत्र व्याख्यातारं पश्यामः। कस्मिन् अर्थे किन्निपात्यते इत्यत आह। ततः अपि पूर्वं तत्र शेषपूर्णेन सूत्रार्थम् आह, नाम कथयति। पश्यन्तु किम्: एते निपात्यन्ते, नाम सिद्धप्रक्रियस्य शब्दस्य सूत्रमाध्यमेन पाठः निपातनम् इति वयं जानीमः। अतः प्रकृते अपि एते निपात्यन्ते। कोऽर्थः? नाम एते के अस्मिन् सूत्रे ये पठिताः वर्तन्ते, के पितृव्य मातुल मातामह पितामह इति 4 शब्दाः। ते 4 शब्दाः अत्र निपात्यन्ते इत्यर्थः। तदेव व्याख्याता कथयति। कस्मिन् अर्थे किं निपात्यते इत्यत आह। तत्र वार्तिकमाध्यमेन अस्माभिः ज्ञायते यत् कस्मिन् अर्थे किम् अत्र निपातितं भवति। नाम साक्षात् सूत्रे निपातितं, परन्तु सूत्रे अपि कस्मिन् अर्थे किं निपातितं। सिद्धः शब्दः पठितश्चेदपि किं किं निर्माय, किं किं योजयित्वा सः शब्दः अत्र निर्मितः इति। नाम तत्र का प्रकृतिः स्वीकृता, कस्य च प्रत्ययस्य कल्पना कृता, कयोः प्रकृतिप्रत्यययोः कल्पनां विधाय तत्र अयं शब्दः निपातितः इति काचित् कल्पना भवति। तच्च अस्माकं कृते वार्तिकैः ज्ञायते। तत्र आद्यं वार्तिकम् उच्यते। पश्यन्तु: पितुर्भ्रातरि व्यत्, तदेव व्याख्याता अपि कथयन् अस्ति, पितुर्भ्रातरि व्यदित्यादिना। तर्हि पश्यन्तु मूले, पितुः अर्थात् पितृ इत्यस्मात् शब्दात्, भ्रातरि नाम पितृ इति शब्दात् व्यत् इति प्रत्ययः निपात्यते। परन्तु कस्मिन् अर्थे? पितुः भ्रातुः अर्थे। अर्थात् अस्माकं यः पिता वर्तते तस्य यः भ्राता वर्तते तस्मिन् अर्थे पितृशब्दात् व्यत् प्रत्ययः निपात्यते अत्र। अर्थात् पितृ इति ऋकारान्तात् शब्दात् व्यत् प्रत्ययं कृत्वा पितृव्य इति शब्दस्य निर्माणं कृतं वर्तते इत्यर्थः। क्व पितृव्य इत्यत्र? एवं खलु? अतः तत्र व्यतः व्य अवशिष्यते। पितृव्य मेलनेन पितृव्य सुप्रत्ययः सस्यऋत्वे विसर्गे। तदेव अग्रे कथयति किम्?
पितुर्भ्राता पितृव्यः। द्वितीयः शब्दः कः अस्ति? मातुल् इति शब्दः। मातुल् इति शब्दे किं किं निपात्यते तत्र उच्यते। किं? मातुर्डुलुच् कोऽर्थः? अर्थात् मातृ इति शब्दात् डुलुच् प्रत्ययः निपात्यते। ततः पितुर्भ्रातरि इति गतवार्तिकं यदस्ति तस्मात् वार्तिकात् भ्रातरि इत्यस्य पदस्य अनुवर्तनं भवति। कुत्र? मातुर्डुलुच् इत्यत्र। अतः अस्य वार्तिकस्य अर्थः कः भवति? मातुः भ्रातरि इत्यस्मिन् अर्थे नाम मातुः भ्राता इत्यस्मिन् अर्थे मातृ इति ऋकारान्तात् शब्दात् डुलुच् इति प्रत्ययः निपात्यते इति अर्थः भवति। अतः मातृ इति शब्दात् डुलुचि डुलचः उल अवशिष्यते, एवं खलु? तदेव व्याख्यातारं पश्यन्तु। मातृशब्दात् डुलुचिटेः इति टिलोपः, नाम मातृशब्दात् डुलुच् प्रत्ययः डुलचः उल अवशिष्यते। सः लित् अपि वर्तते, अर्थात् लित् ल इति यस्य सः लित् अपि वर्तते, अपि च डिदपि वर्तते। तत्र विद्यमानः यः डकारः तस्य इत् संज्ञा अस्ति। अतः तत्र डित्वात् मातृ इत्यत्र यः टिभागः अस्ति, अर्थात् ऋ इत्यस्यैव टि संज्ञा वर्तते, तस्य टेः इत्यनेन सूत्रेण लोपः भवति। अतः मात् उल मातुल इति निर्मीयते, इति शब्दः सिद्धः भवति। अतः मातुलः इति अस्माभिः प्रयुज्यते रूपम्। कः अर्थः मूले कथयति? तत्र मातुर्भ्राता मातुलः, सम्यक्। इदानीम् अग्रे मातामह इति अग्रिमः शब्दः सूत्रे वर्तते मातामह। तस्मिन् मातामह इति शब्दे किं किं निपातितं उच्यते। तत्र वार्तिकम् अस्ति, वार्तिकं पश्यन्तु। मातृपितृभ्यां पितरिडामः च इति, नाम मातृ इति शब्दात् पितृ इति शब्दात् च डामः च प्रत्ययः क्रियते। तत्र मातुः पिता पितुः च पिता यदि क्रमशः अयम् अर्थः अस्माकं विवक्षितः भवति। सम्यक्। तर्हि तदेव तत्र मूले कथयति, पश्यन्तु। मातुः पिता मातामहः, पितुः पिता पितामहः। तत्र व्याख्यातारं पश्यन्तु, कथयति मातृशब्दात् डामः चिटिलोपः, अर्थात् आदौ मातामहः इति शब्दं साधयन्नस्ति व्याख्याता। किं कथयति? मातृ इति ऋकारान्तात् शब्दात् डामहच् इति प्रत्ययः क्रियते। डामहच् इत्यस्मिन् प्रत्यये डकारस्य इति संज्ञा भवति, डित् अस्ति सः, चकारस्यापि इति संज्ञा भवति, चिदपि अस्ति सः। अतः किम् अवशिष्यते? आमः इति अवशिष्यते। अकारान्तः प्रत्ययः अवशिष्टः भवति, आमः इति। तर्हि मातृ आमः डित्वसामर्थ्यात् तत्र टेः इत्यनेन सूत्रेण मातृ इत्यत्र यः ऋवर्णः तस्य लोपः भवति। मात् आमः मेलनेन मातामह इति रूपं जायते। मातामह इत्यस्मात् सुप्रत्ययः भवति, मातामहः इति रूपं सिद्धं भवति। सम्यक्। मातुः पिता इत्यर्थः। इदानीं पितुः पिता इत्यस्मिन् अर्थे अपि तत्र अन्तिमः तृतीयः शब्दः अस्ति खलु सूत्रे, किं? पितामहः। तत्रापि पितृ इत्यस्मात् शब्दात् डामः च प्रत्ययः, तस्य आमः इति अवशिष्यते। डित्वात् तत्र पितृ इत्यत्र ऋवर्णस्य लोपः भवति। अतः पित आमः पितामह मेलनेन पितामह इति सिद्ध्यति। ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति पितामहः इति प्रयोगः अस्माभिः क्रियते। समीचीनम्। इति मातामहः इति रूपं सिद्धं, पितामहः इत्यपि रूपं सिद्धम्। अग्रे कश्चन विशेषः इतोपि उच्यमानः वर्तते। तत्र वार्तिकम् इतोपि किम्? पितामहः इति शब्दसिद्ध्यर्थं तु व्याख्यात्रा उक्तं
एवं पितामहः अर्थात् यथा मातामहः इति रूपं भवद्भिः साधितं तद्वत् पितामहः इत्यपि रूपं सिद्ध्यति इत्यर्थः। अस्तु, तर्हि मातामहः पितामहः इति यद्रूपद्वयं तद्रूपद्वयं तु अस्माभिः तत्र तन्नाम एतदर्थं न तद्रूपं तु अस्माभिः पितुः क्षन्तव्यः मातुः यः पिता अस्ति अस्मिन् अर्थे साधितम्, अपि च पितुः यः पिता अस्ति तस्मिन् अर्थे च साधितं किं मातामहः पितामहः इति। सम्यक्। इदानीं मातुः माता पितुः च माता तत्र कश्चन विशेषः तत्र वार्तिकमुच्यते। पश्यन्तु, अग्रे अस्ति मातरिषिच्च नाम पितुः माता यदि विवक्षिता अस्ति अथवा मातुः माता वा विवक्षिता वर्तते तर्हि तत्र मातृशब्दात् पितृशब्दाच्च मातृपितृभ्यां पितृडामः च इत्यनेन सूत्रेण यः डामहच् इति प्रत्ययः उच्यते सः डामहच् प्रत्ययः षित् भवतु इति। तस्मिन् षित्वातिदेशः क्रियते, षित्वातिदेशः तस्मिन् क्रियते इति। तस्य फलं किं तत्तु अग्रे ज्ञास्यते। आदौ मातरिषिच्च इत्यस्य व्याख्यां कथं करोति तत्र व्याख्याता तत् पश्यन्तु। किं कथयति? मातृपितृभ्यां मातरिडामहच् स च षिद्वत् स च षिद् भवति इत्यर्थः। तत्र डामहच् प्रत्ययः यः मातृशब्दाद् विधीयते पितृशब्दाद् विधीयते, परन्तु मातुः माता यदि विवक्षिता भवति पितुः च माता यदि च विवक्षिता भवति तदा षिद् सः डामहच् भवति। तर्हि डामहचि सति मातामह पितामह इति रूपद्वयमेव लभ्यते, परन्तु तत्रोच्यते षित्वस्य फलं ङीष् इत्यत आह। नाम षित्करणं कुतः? षिद्गौरादिभ्यश्च इत्यनेन सूत्रेण ङीष् भवतु। एतदर्थं तस्य डामहचः तत्र मातुः पितुः च मातुः विवक्षायां तस्य षित्वं भवति। अतः इत्यत आह किमाह मूले पश्यन्तु मातामही पितामही इति। तत्र मातामह इत्यस्मात् शब्दात् ङी प्रत्ययः ङीष् प्रत्ययः केन? षिद्गौरादिभ्यश्च। अतः ङीषः इ अवशिष्यते भत्वात् हकारोत्तरवर्तिनः अकारस्य लोपः। मातामह इ मातामही, एवमेव पितामह इ पितामही इति रूपद्वयम् इदं सिद्ध्यति। अतः मातुः पिता मातामहः, मातुः माता मातामही, पितुः पिता पितामहः, पितुः माता पितामही इति एवं रीत्या तत्र अस्माभिः अनयोः रूपयोः सिद्धिः कर्तव्या भवति। सम्यक्। इति सूत्रे मूले एव नाम पितृव्यमातुल मातामह पितामहाः इत्यस्मिन् सूत्रे ये चत्वारः शब्दाः पठिताः तत् नाम तद् सम्बन्धिनी व्यवस्था काचित् अस्माभिः अत्र पठिता। अस्तु, इदानीम् अग्रिमं वार्तिकम् अत्र अस्ति पठनीयं। तच्च वार्तिकम् एवं भवति। कथम्? अवेर्दुग्धे सोढदूसमरीसचो वक्तव्याः। कथं? पुनः पठामि। अवेर्दुग्धे सोढदूसमरीसचो वक्तव्याः। एवं रीत्या अस्ति तत्र वार्तिकं। तत्र वार्तिकस्य पदच्छेदः द्रष्टव्यः। अवेः, अवेः इति तत्र
षष्ठीविभक्तेः एकवचनं भवति। सम्बन्धषष्ठी तत्र वर्तते। दुग्धे, दुग्धे इति सप्तमीविभक्तेः एकवचनम् अस्ति। ततः सोढ इति दुग्धे इति सप्तम्यन्तं खलु, अग्रिमं पदमस्ति सोढदूसमरीसचः इति तृतीयं पदं वर्तते। तच्च प्रथमाविभक्तेः बहुवचनान्तं वर्तते। विधीयमानं प्रथमान्तं च तत्पदं भवति। अग्रे वक्तव्याः, वक्तव्याः इति प्रथमाविभक्तेः बहुवचनं। के वक्तव्याः इति चेत् सोढदूसमरीसचः, एते वक्तव्याः। एते के सन्ति इति चेत् एते प्रत्ययाः सन्ति। सोढ इति एकः प्रत्ययः अस्ति, दूस इति एकः प्रत्ययः वर्तते, मरीसच इति च कश्चन प्रत्ययः वर्तते। सम्यक्। तत्र एते वक्तव्याः नाम एते प्रत्ययाः भवन्ति। कस्मात्? अवि इत्यस्मात् शब्दात्। परन्तु कस्मिन् अर्थे? अवेः दुग्धार्थे। अविः नाम कः? छागविशेषः, छागी। तस्याः दुग्धम् इत्यस्मिन् अर्थे एते प्रत्ययाः अविशब्दात् वक्तव्याः। तत्र उच्यते व्याख्यात्र वार्तिकस्य अर्थकथनवेलायाम् उच्यते। पश्यन्तु, अवेर्दुग्धम् इत्यर्थे अविशब्दात् सोढ दूस मरीसच एते प्रत्ययाः वक्तव्याः इत्यर्थः। नाम एते प्रत्ययाः तत्र वक्तव्याः सन्ति इति तु वार्तिकस्य अर्थः। इदानीम् अग्रे कश्चन विचारः अत्र उच्यते व्याख्यात्र। रूपाणि अपि साधयिष्यामः। आदौ किं कथयति इति पश्यामः। सोढसकारस्य प्रत्ययावयवत्वात् षत्वम् आशङ्क्याः। नाम का शङ्का क्रियते आदौ अत्र? का आशङ्का क्रियते? सा आशङ्का एव अत्र आदौ अस्माभिः अवगन्तव्या। तत्र सोढ इति यः प्रत्ययः, अपि च सोढ इत्यत्रैव तस्य आदेशप्रत्यययोः इत्यनेन सूत्रेण षत्वं स्यात्। यतः प्रत्ययः अस्ति एषः कः? सोढ इति। एवं खलु? तस्य षत्वं स्यात्। कदा? तत्र यदि इणकोः परतः एषः सकारः भवति तर्हि स च विषयः अस्माभिः अग्रे पठिष्यते। तर्हि आदेशप्रत्यययोः इत्यनेन यदि षत्वं स्यात् तर्हि अविसोढम् इति रूपं न स्यात्। रूपं किं स्यात्? अविषोढम् इति रूपं स्यात्। आदेशप्रत्यययोः इत्यनेन वा अथवा सात्पदाद्योः इत्यनेन वा इति एकवारम् अत्र द्रष्टव्यं स्यात्। एवम् आदेशप्रत्यययोः इत्यनेन एव इत्यनेन प्राप्तं यत् षत्वं तत् षत्वं न भवति। कुतः न भवति? तत्र तत्र उच्यते किं? सकारपाठसामर्थ्यान्नश इति। न प्रत्यये सकारस्य पाठः कृतः। यदि तस्य सकारस्य षत्वमेव अपेक्षितं स्यात् तर्हि षत्वरूपं गुरुभूतं कार्यं किमर्थं करोति स्म? साक्षात् षोढ इति प्रत्ययमेव पठति स्म। एवं खलु? तदेव कथयति व्याख्याता। अन्यथा षोढ इत्येव उपदिशेदिति भावः। अन्यथा नाम षोढ इत्यस्यैव उपदेशं कुर्यात्। षोढ इति शब्दमेव तत्र पठेत्।
परन्तु तथा न पठितवान्। किं पठितवान्? सोढ इति पठितवान्। तर्हि तत्र सकारोच्चारणसामर्थ्यादेव अथवा सकारपाठसामर्थ्यादेव तस्य षत्वं न भवति। अतः अवेः दुग्धम् इत्यस्मिन् अर्थे अवि इत्यस्मात् शब्दात् सोढ इति प्रत्ययः भवति। अविसोढ इत्यवस्थायां सु अं पूर्वरूपादिकं विधाय अविसोढम् इति रूपं सिद्ध्यति। सम्यक् इति तत्र इदम् एकम् उदाहरणं सोढप्रत्यययुक्तम्। अन्यः द्वितीयः प्रत्ययः कः वर्तते तत्र वार्तिके इति चेत् दूस इति प्रत्ययः वर्तते। सम्यक् तत्र प्रयोगः नाम उदाहरणं किम्? अविदूसम्। अर्थः तु सः एव। कः? अवेर्दुग्धम् इत्येव अर्थः। अतः अविशब्दात् दूसप्रत्ययः अविदूस सु अं पूर्वरूपादिकं कृत्वा अविदूसम् इति सिद्ध्यति। तृतीयः प्रत्ययः कः पठितः वार्तिके? मरीसच् इति प्रत्ययः खलु पठितः। मरीसच् इत्यस्य मरीसा इति अवशिष्यते। अतः अवेः दुग्धार्थे मरीस इति प्रत्ययः भवति। अतः अविमरीस, वस्तुतः मरीसच् इति भवति, परन्तु सः चित् चकारस्य इति संज्ञा भवति। अतः अविमरीस इति तत्र शब्दः सिद्ध्यति। ततः सुप्रत्ययः अम् अविमरीसम् इति रूपं सिद्धं भवति। एवञ्च एकस्मिन्नेव अर्थे अस्माभिः त्रीणि रूपाणि अत्र प्रत्ययभेदेन ज्ञातानि। अविसोढम्, अविदूसम्, अविमरीसम्। तर्हि अत्र वाक्यप्रयोगः अपि शक्यते कर्तुम्। अविसोढम् अतीव आरोग्यकरं भवति। अविदूसेन शरीरस्य अविदूसपानेन शरीरस्य रोगप्रतिरोधकशक्तिः वर्धते। एवमेव अविमरीसम् इति शब्दस्य अविमरीसस्य औषधीयाः गुणाः सर्वैः अपि ज्ञायन्ते। एवं रीत्या तत्र वाक्येषु अपि प्रयोगः एतेषां शब्दानां विशिष्टानां शब्दानां भवितुम् अर्हति। तर्हि पश्यन्तु, सोढप्रत्ययः, दूसप्रत्ययः, मरीसच प्रत्ययः इत्येवं रीत्या नूतनाः प्रत्ययाः तत्र अविशब्दादेव भवन्ति, अन्यस्मात् कस्मादपि शब्दान् न भवन्ति। किञ्च तत्र इमानि रूपाणि क्रमशः सिद्ध्यन्ति इति तत्र विषयः अस्माभिः पठितः। सम्यक् एतत् वार्तिकानन्तरं तत्र अन्यत् एकं वार्तिकं पठ्यते। तद् वार्तिकम् एवं भवति। तिलान्निष्फलात् पिञ्जपेजौ इति। एवं खलु? वार्तिकस्य आदौ पदच्छेदः द्रष्टव्यः। तत्र वार्तिके प्रथमं पदं वर्तते तिलात् इति, पञ्चमी विभक्तेः एकवचनं तद्भवति। ततः द्वितीयं पदं वर्तते निष्फलात्, तृतीयं पदं वर्तते पिञ्जपेजौ इति। तत्र नाम वार्तिकस्य अर्थः कः? अर्थः तत्र ज्ञातव्यः। तत्र व्याख्यातारम् अनुसरामः। सः स्पष्टीकुर्वन् अस्ति विषयं। तिलशब्दात् तिलशब्दः ओषधिविशेषे मुख्यः। नाम औषधविशेषः भवति। कः? तिलः। वयं जानीमः भाषायामपि, नाम हिन्द्यादिभाषासु अपि तस्य तिल इत्येव नाम भवति। तत्र तद् औषधं तु अस्ति एव, खाद्यवस्तुरूपेण अपि प्रयुज्यते। मकरसङ्क्रान्त्यादिपर्वसु तिलनिर्मितानां मिष्टान्नानां भक्षणं तु अतीव प्रसिद्धम् अस्माकं भारतीयपरम्परायां
रूढं च सर्वत्र आचर्यते। आसेतु हिमाचलं तिलनिर्मितानि तत्र मिष्टान्नानि भक्ष्यन्ते। औषधिविशेषोऽपि सः वर्तते। कथयति तत्फले तु गौणः नाम तिलफलं किमपि भवति, तस्मिन् फले तु तस्य गौणत्वं वर्तते। तत्फलत्वेन किं विवक्षितं तस्य फलमपि भवति वा इति तु द्रष्टव्यम्। औषधिविशेषत्वेन एव तस्य ग्रहणं भवति इति। अस्तु, अग्रे कथयति तत्र यदा तिलशब्दः निष्फले औषधिविशेषे वर्तते, एवं खलु? नाम वस्तुतः तस्य फलं किम्? अपरार्थः अत्र वस्तुतः वर्तते। तस्य फलं नाम तिलस्य तैलं, तिलस्य तैलं तिलस्य फलम् इत्यर्थः। तर्हि तत्र उच्यते नाम तिलफलार्थे तु तिलशब्दः गौणतया प्रयुज्यते, तत्र तु तैलम् इति व्यवहारः वर्तते। औषधिविशेषः यः स्वयं वर्तते तिलः, तस्य तु तिल इति व्यवहारः। सम्यक्। तत्र उच्यते तत्र यदा तिलशब्दः निष्फले औषधिविशेषे वर्तते, नाम तस्य फलं किमपि नास्ति, तस्मात् किमपि न लभ्यते, तैलादिकं किमपि न लभ्यते। केवले औषधिविशेषार्थे एव सः तिलशब्दः प्रयुज्यते। तदा तस्मात् नाम तादृशतिलशब्दात् स्वार्थे पेज पिञ्ज इति प्रत्ययौ स्तः इति। अस्तु, इति प्रत्ययौ स्तः इति वार्तिकस्य अर्थः। इतोपि अत्र सरलतया यदि वार्तिकस्य अर्थं कथयामि तर्हि तादृशाः तिलाः येषु तैलं न भवति, तेषां यन्त्रे निष्पीडनं कुर्मश्चेदपि किमपि नैव निस्सरति। तादृशाः तिलाः यदि वक्तव्याः तर्हि तिलशब्दात् तत्र पिञ्जप्रत्ययः पेजप्रत्ययश्च कर्तव्यः। पिञ्जपेजौ इत्युक्तम् अस्ति। पिञ्जप्रत्ययः पेजप्रत्ययश्च क्रमशः भवति। तर्हि तत्र उदाहरणं दीयते तिलपिञ्जः। तर्हि तिलपिञ्जः इत्यत्र कथं तस्य विग्रहः इति चेत् वन्ध्यस्तिलः इत्यर्थः तत्र उच्यते खलु। अग्रे कथयन् अस्ति वन्ध्यस्तिलः इत्यर्थः, अर्थात् निष्फलः तिलः, यस्य किमपि फलं नास्ति, यस्मात् तैलरूपं किमपि फलं न निस्सरति, यत् शुष्कं जातं वर्तते इदानीं, तादृशः तिलः यः भवति सः तिलः निष्पिञ्जः तिलः भवति इत्यर्थः। सम्यक्। इति तु पिञ्जप्रत्यये पक्षे। पेजप्रत्यये पक्षे तिलपेजः। तत्र पञ्जाबीभाषायाम् एका उक्तिः स्मर्यते, नाम यः निर्बलं भवति, किमपि कार्यं कर्तुं न शक्नोति, बहिर्भागात् तु दृश्यते, आम् अरे एषः तु उत्तमः अस्ति, तदा तान् वदामः, ओ बायि एन तिलाचित तेलिनी, नाम एतेषु तिलेषु तैलमेव नास्ति, नाम निष्प्रयोजकाः एते तिलाः, अतः तादृशेभ्यः अस्माभिः प्रयोगः कर्तुं शक्यते। तिलपिञ्जाः नाम लाक्षणिकः प्रयोगः यदि कर्तव्यः, अरे यूयं तु तिलपिञ्जाः अथवा यूयं तु तिलपेजाः किमपि न कुर्वन्ति, द्रष्टुमेव सन्ति, परन्तु सः प्रयोगः लाक्षणिकः। अत्र तु अस्माभिः वास्तविकता उच्यमाना वर्तते, अभिधया उच्यमानं वर्तते। अर्थः उक्तः एव वन्ध्यस्तिलः, नाम यस्मात् किमपि न निस्सरति, तैलादिकं किमपि नोत्पद्यते, न लभ्यते, तादृशाः तिलाः यदि वक्तव्याः तर्हि पिञ्जप्रत्ययस्य पेजवा प्रत्ययस्य तत्र प्रयोगः कर्तव्यः। अतः तिलपिञ्जः तिलपेजः इति तत्र उदाहरणं साधनीयं। सम्यक्। इति एकं वार्तिकम्। इतोपि अत्र अन्यद्वार्तिकम् अस्ति, किं पिञ्जश्छन्दसि डिच्चा इति। तत्र कथयति, नाम पिञ्जप्रत्ययः यः वर्तते खलु, सः प्रत्ययः नाम गतवार्तिकेन यः प्रत्ययः विहितः, कः प्रत्ययः? पिञ्जप्रत्ययः। सः प्रत्ययः छन्दसि नाम वेदविषये डित् भवति।
एवं खलु तस्मिन् डित्वातिदेशः क्रियते इत्यर्थः तस्य प्रयोजनं किं तिल्पेञ्जः इति उदाहरणं सिद्ध्येत् प्राक्तनवार्तिकेन तु तिलपिञ्जः इति उदाहरणं साधितम् इदं किम् उदाहरणमस्ति तिल्पिञ्जः तिलपिञ्जः तिल्पिञ्जः अनयोः कश्चन भेदः कः भेदः यत् लकारोत्तरवर्ती यः अकारः सः न श्रूयते अयं भेदः सम्यक् अतः तत्र पिञ्ज इति यदा इति प्रत्ययः यदा डित् क्रियते तर्हि तस्य डित् सामर्थ्यात् तिल इत्यत्र लकारोत्तरवर्ती यः अकारः तस्य लोपः भवति अतः तिल् इत्येतावदेव अवशिष्यते तिल्पिञ्ज इति ततः सुप्रत्ययः सस्य ऋत्विसर्गे सति तिल्पिञ्जः इति रूपं तत्र सिद्धं भवति सम्यक् क्व छन्दसि वेदे तर्हि वैदिकप्रक्रियायामेव वक्तव्यमिदं वार्तिकम् अत्र कुतः उच्यते इति प्रसङ्गानुरोधेन उच्यते प्रसङ्गानुरोधेनैव पाणिनिनापि तत्तत् विधानसमये तत्तत् वैदिकीव्यवस्था अपि अष्टाध्याय्यां तत्र उक्ता अतः अष्टाध्यायिक्रमं तु अस्माभिः आदरणीयमेव प्रक्रियाक्रमः एषः पठनीयः नाम गुरुमुखात् वा श्रोतव्यः परन्तु पाणिनिक्रमस्य एव लोकोपकारकत्वं वेदोपकारकत्वं च अस्तु अत एव अष्टाध्यायीं पुरतः उपस्थाप्य एव प्रक्रियां पठेम भवतु नाम तर्हि अग्रे एतावान् अस्मिन् सूत्रे अस्मिन् वार्तिके विशेषः व्याख्याता कथयति इति देवतार्थकाः नाम एतावत्पर्यन्तं देवतार्थकाः तत्र सम्पन्नाः यद्यपि पितृव्यमातुलपिता मातामहपितामहाः इत्यत्र अपि च एषु वार्तिकेषु तत्र सास्यदेवता इति अर्थः नास्ति तथापि आदिशब्देन तेषु एव तेषामपि अन्तर्भावः कर्तव्यः अर्थात् देवतार्थकाः इति उक्तं खलु देवताद्यर्थकाः इति वक्तव्यं वस्तुतः एवं किल अतः तत्र एवं कश्चन विशेषः अत्र प्रवृत्तः इदानीं वयम् अग्रिमे अर्थे प्रविशामः अग्रिमः अर्थः भिन्नः अर्थः भवति सूत्रमपि भिन्नं भवति तत्र सूत्रं भवति अग्रिमं तस्य समूहः इति तत्र सूत्रे द्वे पदे स्तः एकं पदं वर्तते तस्य षष्ठीविभक्तेः एकवचनम् अस्ति तत्र मूलशब्दः तच्छब्दः अस्ति ततः समूहः इति प्रथमाविभक्तेः एकवचनान्तं वर्तते सम्यक् अतः तत्र नाम किं किम् अनुवर्तते तद्द्रष्टव्यम् इति चेत् समर्थानां प्रथमाद्वा तद्धिताः ज्ञाप्रादिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि अत्र अनुवर्तते सम्यक् किं कथयति व्याख्याता इति द्रष्टव्यम् अपि च अष्टाध्यायीम् अपि भवन्तः स्युः पश्यन्तः एव इति अहं भावयामि तत्र पितृव्यमातुलमातामहपितामहाः इति सूत्रसमनन्तरमेव इदं सूत्रं वर्तते किं तस्य समूहः इति सम्यक् एवञ्च व्याख्याता कथयति पश्यन्तु इनित्रकट्यचश्च इति यावदिदम् अनुवर्तते पञ्चाशं सूत्रं भवति भोः किम् इनित्रकट्यचश्च अस्मिन्नेव पादे पश्यन्तु सूत्रक्रमं पश्यन्तु अष्टाध्यायी अस्ति खलु पुरतः तस्य समूहः भिक्षादिभ्यो गोत्रोक्षोट्रोरभ्रराजराजन्य वत्स मनुष्याजाद्विं केदाराद्यञ्च ठञ्कवचनचश्च
ब्राह्मणमाणवाडवाद्यन् ग्रामजनबन्धुभ्यस्तृ अनुदात्तादेरिं खण्डिकादिभ्यश्च चरणेभ्यो धर्मवत्। ततः अचित्तहस्तिधेनोष्ठक् केशाश्वाभ्याङ्यञ्छावन्यतरस्यां पाशादिभ्यो यः खलगोरथात् इनित्रकट्यचश्च ये तावत् सूत्रं यावत् तत्र अस्माभिः ये प्रत्ययाः पठनीयाः येभ्यश्च शब्देभ्यः पठनीयाः ते प्रत्ययाः तस्य समूहः इत्यस्मिन् अर्थे सन्ति पठनीयाः इति तत्र विशेषः बुद्धौ स्थापनीयः। सम्यक्। तर्हि एतावदुक्त्वा अग्रे कथयति व्याख्याता अस्मिन् अर्थे नाम तस्य समूहः इत्यस्मिन् अर्थे प्रथमोच्चारितात् षष्ठ्यन्तात् प्राग्दीव्यतीयाः अणादयः यथासम्भवं स्युः। नाम अणादयः प्रत्ययाः यथासम्भवं भवन्ति इत्यर्थः। कस्य अयम् अर्थः? तस्य समूहः इत्यस्य अयम् अर्थः। नाम प्रथमोच्चारितः शब्दः नाम अत्र प्रथमं पदं किं वर्तते इति चेत् तस्य इति प्रथमं पदं वर्तते। एवं किल? तस्मिन् प्रथमे पदे तत्र नाम तेन कस्य निर्देशः करिष्यते इति चेत् विग्रहे षष्ठ्यन्तस्य निर्देशः करिष्यते इति तु विषयः स्पष्टः। एवं खलु? तर्हि तादृशात् प्राग्दीव्यतीयाः अणादयः प्रत्ययाः भवन्ति यथासम्भवं। नाम यत्र निर्देशः न कृतः वर्तते तत्र तु अणेव यत्र प्रत्ययः नोक्तः वर्तते तत्र तु उत्सर्गतया अणेव। यत्र प्रत्ययः निर्दिष्टः वर्तते अणभिन्नः सः तु अपवादः इति वयं जानीमः, पूर्वादारभ्य पठन्तः स्मः। समीचीनम्। अस्तु। इति तस्य समूहः इत्यस्य अर्थः उक्तः। अग्रे कथयति अचित्तहस्तिधेनोष्ठक् इत्याद्यपवादविषयं परिहृत्योदाहरति। नाम अग्रे सूत्रमागमिष्यति एकं 47 सूत्रं। तेन अचित्तवाचकेभ्यः हस्तिशब्दात् धेनुशब्दात् च तस्य समूहः इत्यस्मिन् अर्थे ठक् प्रत्ययः वक्ष्यते, अग्रे वक्ष्यते। सः ठक् तत्र उत्सर्गस्य अपवादः। उत्सर्गः कः? अण्। सः केन ज्ञाप्यते? तदेव प्राग्दीव्यतोण् इत्यनेन खलु ज्ञापितः। अतः तत्प्रबाध्य अयं ठक् तत्र प्रवर्तते, परन्तु यस्मिन् स्थाने ठक् न प्रवर्तते तादृशम् अपवादव्यतिरिक्तं स्थलम् उदाहरति। तदेव किं कथयति इत्यादि अपवादविषयं परिहृत्य उदाहरति। नाम यत्र तेषाम् अपवादानाम् अग्रे ठगादीनां प्रवृत्तिः न भवति तादृशम् उदाहरणं चित्वा स्वीकृत्य अत्र उदाहरति। नाम यत्र तस्य समूहः इत्यस्मिन् अर्थे केवलः औत्सर्गिकः एव प्रत्ययः भवति तादृशम् उदाहरणम् आदाय अत्र प्रस्तौति इत्यर्थः। सम्यक्। तर्हि किम् उदाहरणम्? उदाहरणमस्ति काकम् इति। तत्र कथं विग्रहः इति चेत् काकानां समूहः इति काकम्। तत्र तस्य इति एकवचनान्ततया तस्य समूहः इति सूत्रे तस्य इति एकवचनान्ततया निर्देशस्तु सामान्यतया तत्र द्विवचनं वा बहुवचनं वा सर्वविधः अपि विग्रहः कर्तुं शक्यते। अतः तस्य इति तु एकवचने अस्ति। तत्र विग्रहे काकानाम् इति षष्ठ्यन्तं कथं स्वीकृतम् इति चेत् समूहः एकस्य न सम्भवति इत्यपि कारणम्। अपि च एकत्वं तु तत्र सामान्याभिप्रायपरकं सूत्रे प्रयुक्तं यत् तस्य इति। नाम षष्ठीज्ञापकं तेन षष्ठ्याः बहुवचनमपि गृहीतुं शक्यते, तत्र क्लेशो नास्ति। अतः विग्रहः क्रियते किं
काकानां समूहः। काकं नाम काक इत्यस्मात् शब्दात् औत्सर्गिकः अण। कस्मिन् अर्थे? तस्य समूहः इत्यस्मिन् अर्थे। अतः काक अण पर्जन्यलक्षणप्रवृत्त्या आदिवृद्धिः काक अ भत्वात् अकारलोपः काक इति रूपमेव सिद्ध्यति। काक इत्यस्मात् सूत्रात् अम् इत्यस्मात् शब्दात् अम् तस्य पूर्वरूपं काकम् इति रूपं सिद्धं भवति। सम्यक्। द्वितीयम् उदाहरणं दत्तं बाकं। कथं विग्रहः? बकानां तत्र समूहः इत्यस्मिन् अर्थे बक इत्यस्मात् शब्दात् अणप्रत्ययः भवति। अतः बाक् बाकासु अं पूर्वरूपं बाकम् इति रूपं सिद्ध्यति। सम्यक्। तत्र व्याख्याता कथयति समूहप्रत्ययान्तानां नपुंसकत्वं लोकात्। नाम समूहप्रत्ययान्ताः सन्ति ये शब्दाः, तेषां शब्दानां नपुंसकलिङ्गत्वं यद्वर्तते तद् नपुंसकलिङ्गत्वं लोकात् आश्रीयते। व्याकरणे कदाचित् तत्र विशिष्य नियमः नापि स्यात्, परन्तु लोके नाम संस्कृतलोके तत्र समूहार्थे नपुंसकलिङ्गं प्रयुज्यमानं दृश्यते इति कृत्वा तथा लोकात् सङ्कलय्य एव अत्रापि नपुंसकलिङ्गस्य आश्रयणं क्रियते इत्यर्थः। सम्यक्। इति एतावान् विशेषः तस्य समूहः इति सूत्रगतः एतस्य च उदाहरणेषु वर्तन्ते। परन्तु अयमर्थः अग्रिमविद्यमानेषु सूत्रेषु अन्तर्भविष्यति इति सत्यम्। अतः अस्य सूत्रस्य सम्बन्धः उत्तरवर्तिभिः सूत्रैः सह अपि नूनं वर्तते। नाम इनित्रिविट्टिकचश्च कथं सूत्रम्? इनित्र्यकट्यचश्च इति सूत्रं यावत् तत्र तस्य समूहः इत्यस्य सम्बन्धः भविष्यत्येव। सम्यक्। ततः अग्रिमं सूत्रं तत्र भवति भिक्षादिभ्योऽण् इति। सम्यक्। साक्षात् अग्रिममेव सूत्रं भवति। तस्मिन् सूत्रे तत्र द्वे पदे भवतः भिक्षादिभ्यः इति एकं पदं भवति, अण इति च द्वितीयं पदं भवति। तत्र भिक्षा आदौ येषां ते भिक्षादयः तेभ्यः भिक्षादिभ्यः इति तत्र विग्रहः अस्माभिः ज्ञातव्यः। तत्रोच्यते नाम अत्र किं किम् अनुवर्तते इति द्रष्टव्यं। तदेव तस्य समूहः इति एकं तु प्राधान्येन आगच्छत्येव। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतदपि सर्वम् अत्र लभ्यते। तत्र अस्माभिः भिक्षादिगणे के शब्दाः सन्ति पठिताः तद्विषये किञ्चिदेकवारं सः गणपाठः द्रष्टव्यः। वयं गणपाठं पश्यामश्चेत् तत्र भिक्षा, गर्भिणी, क्षेत्र, करीष, अङ्गार, चर्मिन्, धर्मिन्, सहस्र, युवती, पदाति, पद्धति, अर्थवन् क्षन्तव्यः अथर्वन्, दक्षिणा, भरत, विषय, श्रोत्र इति एते शब्दाः भिक्षादिगणे पठिताः वर्तन्ते। समीचीनम्। इदानीम् अत्र कथयति तस्य व्याख्यातारं पश्यन्तु। तस्य समूह इत्येव भैक्षम् इति। तत्र भिक्षाणां समूहः भैक्षम् इत्युच्यते। भिक्षाः भवन्ति खलु। यथा चिन्तयन्तु, गुरुकुले ब्रह्मचारिणः सन्ति। प्राचीनगुरुकुलपरिपाट्याम् अथवा प्राचीनकाले गुरुकुलानि कथं प्रचलन्ति स्म? नाम अद्यत्वेपि क्वचित् अद्यत्वे यद्यपि विरलानि तादृशानि गुरुकुलानि, परन्तु अद्यत्वेपि तादृशानि वर्तन्ते। अतः तत्र ब्रह्मचारिणः नाम माणवकाः ये भवन्ति स्म ते
नगरं गच्छन्ति स्म, गत्वा भिक्षाटनं कुर्वन्ति स्म। तर्हि सर्वोऽपि ब्रह्मचारी सदृशीमेव भिक्षाम् आनयति इति न भवति स्म। आनीय स्थापयन्ति स्म एकस्मिन् महाप्रकोष्ठे। तर्हि तत्र बहूनां भिक्षाणां समूहः यः जायते स्म, तादृशः कश्चन समूहः भिक्षाणाम् अस्माभिः वक्तुं शक्यते भैक्षम्। तत्र भिक्षा इत्यस्मात् शब्दात् भिक्षादिभ्योऽण् इत्यस्मात् सूत्रात् अणप्रत्ययः, भिक्षा अ आदिवृद्धिः ई स्थाने ऐ, भैक्षा ततः आ इत्यस्य लोपः, भैक्ष आ भैक्ष सुप्रत्ययः अं पूर्वरूपं भैक्षम् इति तत्र उदाहरणं सिद्धं भवति। समीचीनम्। अग्रे किं कथयति? अत्र अचित्तहस्तिधेनोष्ठक् इति वक्ष्यमाण ठगपवादोण तदेव सूत्रं दृष्ट्वा ज्ञायते एकवारं तु किं भिक्षादिभ्योऽण् किं भोः, किमर्थम् अत्र अणप्रत्ययस्य विधानम् इति काचित् जिज्ञासा उदेति। अणप्रत्ययः व्यर्थः खलु, का वा आवश्यकता तस्य इति चेत् तथा न। अणप्रत्ययः अत्र अपेक्षितः। कुतः? यतः सत्यं यद्यपि औत्सर्गिकः अण प्राग्दीवीयतोण् इत्यनेन यद्यपि अण भवति, परन्तु अत्र अण पुनः कुतः इति चेत् भिक्षा इत्यस्मात् शब्दात् अचित्तहस्तिधेनोष्ठक् इत्यनेन सूत्रेण ठक् प्रत्ययः प्राप्तः भवति। यतः भिक्षा इति शब्दः अथवा भिक्षा इति शब्दः अचित्तवाचकः वर्तते। कुतः? भिक्षायाः चित्तं न भवति, एवं खलु। अतः एव तत्र ठक् प्रत्ययः प्राप्तः। सः ठक् तु औत्सर्गिकेन अणाबाधितुं न शक्यः, यतः औत्सर्गिकस्य अणः बाधः तेन ठका क्रियते। अतः तस्य ठकः बाधनाय एतस्मिन् सूत्रे अणप्रत्ययस्य विधानं कृतं। तर्हि औत्सर्गिकस्य अणः बाधकः ठक्, अचित्तहस्तिधेनोष्ठक् इत्यनेन विधास्यमानः ठक्, अपि च तस्यापि ठकः बाधकः अयम् अण् भवति इत्यर्थः। अतः भैक्षम् इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे तत्र उच्यते, द्वितीयम् उदाहरणं पश्यन्तु। मूले किं गर्भिणीनां समूहः गार्भिणम् इत्युच्यते। बह्व्यः सन्ति, ताः बह्व्यः गावः वा अजाः वा स्त्रियः वा उष्ट्र्यः वा याः काः अपि याः गर्भिण्यः वर्तन्ते ताः अत्र उच्यन्ते। आं, तर्हि तत्र गार्भिणम् इति रूपं साधनीयं। तर्हि तद् गर्भिणीनां समूहः गार्भिणम् इति खलु उच्यते। तर्हि गर्भ इति शब्द आदौ रूपं साधयामः। अत्र कश्चन विशेषः अस्ति, तं विशेषं पश्चात् चिन्तयिष्यामः। गर्भिणीनां समूहः गार्भिणं। तर्हि गर्भिणी इत्यस्मात् शब्दात् तत्र ठञ् इति क्षन्तव्यः, अण् इति प्रत्ययः भवति। केन? भिक्षादिभ्योऽण् इत्यनेन। तर्हि गर्भिणी अण्, आदिवृद्धिः गार्भिणी इदानीं भत्वात् गार्भिणी इत्यत्र णकारोत्तरवर्ती यः ईकारः अस्ति तस्य लोपः भवति। अतः गार्भिण् गार्भिण सुप्रत्ययः ततश्च तस्य स्थाने अमादेशः पूर्वरूपादिकं कृत्वा गार्भिणम् इति रूपं तत्र सिद्धं भवति। सम्यक्। इति कश्चन विशेषः अत्र वर्तते। ततः तत्र अत्र कश्चन विशेषः इतोपि वर्तते गार्भिणमिति शब्दमादाय। नाम प्रकृते अण्, गर्भिणी इत्यस्मात् शब्दात् अण् प्रत्ययः
भवतु एतदर्थं गर्भिणीशब्दः भिक्षादिगणे किमर्थं पठितः इति प्रश्नः उदेति। यथा भिक्षाशब्दः भिक्षादिगणे पठितः कुतः पठितः? अचित्तः स्थितेनोष्ठक् इत्यनेन सूत्रेण ठक् प्राप्तः भवति स्म, सः ठक् न भवेत् भिक्षा इत्यस्मात् शब्दात् तत्र अणेव भवतु एतदर्थं तत्र भिक्षा इति शब्दः गणे उपात्तः इति अस्माभिः ज्ञायते, वक्तुं शक्नुमः। परन्तु गर्भिणीशब्दः यः वर्तते तस्मात् अन्यः प्रत्ययः कः प्राप्तः यस्य बाधनार्थं प्रकृते अण् वक्तव्यः। यश्च अण् औत्सर्गिकेण अण् न सिद्ध्यति। औत्सर्गिकः अण् नाम तदेव प्राग्दीव्यतोण् इत्यनेन न सिद्ध्यति। यतः प्राग्दीव्यतोण् इत्यनेन यः अण् विधीयते तस्य अणः स्थाने अथवा तस्य अणः अपवादः कश्चन निश्चयेन अत्र प्राप्यमाणः स्यात्। यस्य च बाधः प्रकृते तत्र अमुना सूत्रेण क्रियते। तर्हि कः सः प्रत्ययः अस्ति वा न वा इति सः विचारः अत्र इदानीं चर्च्यते। पश्यन्तु किं गार्भिणम् उच्यते। किमुच्यते? गर्भशब्दात् मत्वर्थीये इन् प्रत्यये कृते प्रत्ययः परश्च आद्युदात्तश्च इति इकारस्य उदात्तत्वे। एवं खलु? अनुदात्तं पदमेकवर्जम् इति शिष्टस्य अनुदात्तत्वे गर्भिन् शब्दः अनुदात्तादिः। अवगम्यते वा? गर्भिणी इत्यत्रापि मूलशब्दः कः? गर्भिन् इति मूलशब्दः वर्तते। तत् कथं सिद्ध्यति? तदेव कथयति, आरम्भात् प्रक्रियां दर्शयति। नाम गर्भशब्दात् मत्वर्थीये इन् प्रत्ययः अत्र क्रियते। एवं खलु? केन? अत इनेठनौ इति। यतः गर्भशब्दः तत्र अदन्तः वर्तते, अतः कृत्वा सम्यक् तर्हि का स्थितिः जायते? गर्भ इन् भत्वात् अलोपः गर्भिन्। गर्भिन् इति मूलप्रातिपदिकं सिद्धं भवति। समीचीनं। कथयति? प्रत्ययः परश्च आद्युदात्तश्च। आद्युदात्तश्च इत्यनेन इकारस्य उदात्तत्वं भवति। नाम यः प्रत्ययः वर्तते स च परः, नाम प्रातिपदिकात् परतः एव विधीयते। तस्मिन् प्रत्यये यः आदिः वर्तते सः उदात्तः भवति। यतः प्रत्ययः परश्च इति एतत् सूत्रद्वयसमनन्तरमेव आद्युदात्तश्च इत्यपि सूत्रं खलु पठितं भवति। अतः तेन इकारस्य उदात्तत्वं क्रियते। सत्यं। तर्हि गर्भिन् इत्यत्र यः इकारः प्रत्ययस्य आद्यः तस्य उदात्तत्वं सम्पद्यते। उदात्तः सः सम्पन्नः यदि तर्हि एकं सूत्रं वर्तते अनुदात्तं पदमेकवर्जं। नाम एकः यः उदात्तसंज्ञकः कश्चन स्वरः कस्मिंश्चित् शब्दे भवति तद्विहाय अन्यद् यद् अन्यः यः भागः अवशिष्टः सः अनुदात्तः भवति इत्युच्यते। तर्हि तत्र कथ्यते अनुदात्तं पदमेकवर्जम् इति शिष्टस्य अनुदात्तत्वे। एवं खलु? नाम अवशिष्टः यावान् शब्दः इकारं विधाय तस्य अनुदात्तत्वे गर्भिन् शब्दः अनुदात्तादिः। नाम गर्भिन् शब्दः यः अस्माकं सविधे लभ्यते सः अनुदात्तादिः भवति, तस्य अनुदात्तादित्वं भवति इति। सम्यक् तद्बुद्धौ स्थापनीयम्। अनुदात्तादित्वं कथम् अत्र लब्धं तदर्थं यद्यपि कदाचित् भवद्भिः तत्र सूक्ष्मतया अनुदात्तं पदमेकवर्जम् इति सूत्रम् अथवा तदेव तत्र आद्युदात्तश्च इति वा सूत्रं तत्र द्रष्टव्यं भवति। सम्यक्। अस्तु, तर्हि किमुच्यते? गर्भिन् शब्दः अनुदात्तादिः सम्पन्नः। सम्यक्। अग्रे उच्यते ततो नान्तलक्षणङीषि तस्य अनुदात्तसुप्पितौ इत्यनुदात्तत्वे गर्भिणीशब्दोऽपि अनुदात्तादिः एव। सम्यक्। इतः अग्रे ततो इत्यतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः गर्भिणीशब्दस्य विचारः
अनुवर्तमानः वर्तते, न समाप्तः वर्तते। यद्यपि गर्भिणी इत्यस्य शब्दस्य रूपसिद्धिः तु अस्माभिः कृता। गर्भिणीनां समूहः गार्भिणं भवति इत्यपि यद्यपि अस्माभिः साधितं, परन्तु तत्र विशिष्टः विचारः, नाम यः विचारः अस्माभिः आरब्धः, नाम कः तादृशः अत्र प्रत्ययः अथवा का तादृशी अव्यवस्था आरब्धा यत् औत्सर्गिकेन अणासिद्धे पुनः अत्र अणः आरम्भः कर्तुम् आपतितः इत्यर्थः। सम्यक्। एवञ्च तं विषयं, तस्य विषयस्य रहस्योद्घाटनम् अग्रिमे पाठे भविष्यति। अद्य तावत् वयम् एतावदेव पठामः। अत्रैव मङ्गलाचरणं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च रक्ताद्यर्थकप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र त्रयोदशः पाठः सम्पन्नः भवति। नमः सर्वेभ्यः श्रोतृभ्यः।